श्रीसूर्यप्रातः स्मरणस्तोत्रम् प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनूर्यजुंसि सामानि यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षयं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः स सर्वव्याधिविनिमुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनूर्यजुंसि सामानि यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षयं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः स सर्वव्याधिविनिमुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनूर्यजुंसि सामानि यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षयं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः स सर्वव्याधिविनिमुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनूर्यजुंसि सामानि यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षयं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च
वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः स सर्वव्याधिविनिमुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामानि यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षयं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः स सर्वव्याधिविनिमुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामानि यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षयं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः स सर्वव्याधिविनिमुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामानि यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षयं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरेणुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः
स सर्वव्याधिविनिर्मुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छयं चिन्तरूपम्। प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च। प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः स सर्वव्याधिविनिर्मुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छयं चिन्तरूपम्। प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च। प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः स सर्वव्याधिविनिर्मुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छयं चिन्तरूपम्। प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च। प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः स सर्वव्याधिविनिर्मुक्तः परं सुखं वाप्नुयात्। प्रातः स्मरामि तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंसि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलच्छयं चिन्तरूपम्। प्रातर्नमामि तरणिं तनुवाङ्गनोभिः ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्चितं च
वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भर्जामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानुः प्रातःकाले पठेत्तु यः स सर्वव्याधिविनिर्मुक्तः परं सुखं वाप्नुयात्।